भगवान शिव को समर्पित 12 ज्योतिर्लिंग। सोमनाथाय नमः। ॐ मल्लिकार्जुनाय नमः। ॐ महाकालेश्वराय नमः। ॐ ओंकारेश्वराय नमः। ॐ वैद्यनाथाय नमः। ॐ भीमशङ्कराय नमः। ॐ रामेश्वराय नमः। ॐ नागेश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ त्र्यम्बकेश्वराय नमः। ॐ केदारेश्वराय नमः। ॐ भुस्मेश्वराय नमः।